देव्यः दितिरन्नरुण सन्तिपूकाश्रु ददातनः स्वस्ति ध्यावा पठति स्वस्ति स्वस्ति वायुमुपब्रुवामि सोमं स्वस्ति भुवनस्यः यस्पति बृहस्पति शरगणगुं स्वस्ति स्वस्ति आदित्यासु भवन्तु नः श्रीदेवानो अद्य स्वस्ति वैशानरो वसुरग्निः स्वस्ति देवाभुवः स्वस्ति शशुनुपातिवसः स्वस्ति मित्रावरणः सत्यवत्यै देवते स्वस्ति निरसाग्निशः स्वस्ति नो चन्द्रवसाय पुनर्दहता घटता जानता संगमी महि स्वस्य नमताक्षिमश्री महद्भूतं भाष्यं देवतानां महत् असुरग्निमित सकम समसबुद्ध सुनाम विहारे महा अंगहो पंचमांगमता ताक्षिम प्रतिपाणी शरण भगवती संसमादेश भजनो ओषो सुगमांग राधो ओमानो भद्राः कृतवेन सदुदब्दासु अपरिताः सा उद्विदाः देवानो यथा सर्वगतपदे असन्न प्रायो तारो दिवे दिवे देवानां भद्राः संविदितां देवानागुं दादिगुणो निवतामः देवानागुं सविवसेदभाव वयं देवाना आयोः प्रतरन्ति तान् पूर्वया देवता हुमयवान् भागान् अन्नोवातो मयं वाग्भीतवाणः सुं सुतो मयो युवस्तदसना शृणन्तं दिशं तमीशानं जगतः देवदिनसे हुमयवायम् मुखानो यथा वेदसाम समदे लक्षतापा दग्धः स्वस्ति शस्त्रेन्दु सर्वाः स्वच्छिनः पूखावस्वेदाः सुतदस्तासु अरिष्टेमि शत्रुनु दशदाधो विगदस्ता मर्ताः प्रस्मात् शुभं यावानो विधेयज्ञः अग्निजु